ॐ ॐ ॐ श्री गणेशाय नमः। ॐ श्री सरस्वत्यै नमः। ॐ श्री गुरुभ्यो नमः। समस्तजनकल्याणे निरतं करुणामयं नमामि चिन्मयं देवं सद्गुरुं ब्रह्मविद्वरं सद्गुरुं ब्रह्मविद्वरं यो अन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश हस्तचरणश्रवणत्वगादीन् प्राणान् नमो भगवते पुरुषाय तुभ्यम्। प्राणान् नमो भगवते पुरुषाय तुभ्यम्। ॐ नमो भगवते वासुदेवाय। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। ईश्वरः परमः कृष्णः सच्चिदानन्दविग्रहः अनादिरादिर्गोविन्दः सर्वकारणकारणम् कृष्णं नारायणं वन्दे कृष्णं वन्दे व्रजप्रियं कृष्णं द्वैपायनं वन्दे कृष्णं वन्दे प्रथासुतं सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रयविनाशाय श्रीकृष्णाय वयं नुमः। रमापतिपदाम्भोज परिस्फुरति मानसं सेनापतिमहं वन्दे विश्वक्सेनं निरन्तरम् प्रह्लाद नारद पराशर पुण्डरीक व्यासम्बरीश शुक शौनक भीष्मदाल्भ्यान् रुक्माङ्गदार्जुन वसिष्ठ विभीषणादीन् पुण्यानिमान् परमभागवतान् स्मरामि। ॐ नमो भगवते वासुदेवाय। जन्माद्यस्य यतोऽन्वयादितरतः चार्थेष्वभिज्ञस्वराट् तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यत्सूरयः तेजो वारिमृदां यथा विनिमयः यत्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकम् सत्यं परं धीमहि धर्मः प्रोज्झितकैतवोऽत्र परमः निर्मत्सराणां सताम् वेद्यं वास्तवमत्र वस्तु शिवदं तापत्रयोन्मूलनम् श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यतेऽत्र कृतिभिः शुश्रूषुभिस्तत्क्षणात् निगमकल्पतरोर्गलितं फलं शुकमुखादमृतद्रवसंयुतम् पिबत भागवतं रसमालयम् मुहुरहो रसिका भुवि भावुकाः यं प्रव्रजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरह कातर आजुहाव पुत्रेति तन्मयतया तरवोऽभिनेदुः तं सर्वभूतहृदयं मुनिमानतोऽस्मि यस्वानुभावमखिलश्रुतिसारमेकम् अध्यात्मदीपमतितितीर्षतान्तमोघम् संसारिणां करुणयाः पुराणगुह्यम् तं व्याससूनुमुपयामि गुरुं मुनीनाम् नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरये कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। नमः पङ्कजनाभाय नमः पङ्कजमालिने नमः पङ्कजनेत्राय नमस्ते पङ्कजाङ्घ्रये यस्य भगवताख्या सर्वेषां भक्तिधारिणां
स एव करुणा सिन्धुः बोधितात्मा गुरुर्मम। तस्मै श्रीवासुदेवाय धरणीसुररूपिणे गुरुवायुपुरेशाय तुभ्यं श्रीगुरवे नमः। शङ्खचक्रगदा पद्मधारिणे गुरुरूपिणे गुरुवायुपुरेशाय वासुदेवाय ते नमः। संसारसागरे मग्नं दीनं मां करुणानिधे कर्मग्राहगृहीताङ्गं मामुद्धर भवार्णवात्। श्रीमद्भागवताख्योऽयं प्रत्यक्षः कृष्ण एव हि स्वीकृतोऽसि मया नाथ मुक्त्यर्थं भवसागरे। मनोरथो मदीयोऽयं सफलः सर्वथा त्वया निर्विघ्नेनैव कर्तव्यः दासोऽहं तव केशव। शुकरूपप्रबोधज्ञ सर्वशास्त्रविशारद एतत्कथा प्रकाशेन मदज्ञानं विनाशय। पीताम्बरं करविराजितचक्रशङ्खं कौमोदकी सरसिजं करुणासमुद्रम् राधासहायमतिसुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि। वातालयेशमनिशं हृदि भावयामि। Pranams to the Lord. Pranams to all the Mahatmas in tonight's Srimad Bhagavad Mahapuran session. We are still in first canto only, about to finish it, doing chapter 17. We have seen the first 21 mantras. We have to begin from 22. But we have not read the meaning of mantras 17 to 21. I had not chanted it. So first we'll do that and then we'll start. Dharma replied, "Such an assurance of protection to the distressed is quite becoming of you." The sons of Pandu, whose hosts of virtues compelled the divine Shri Krishna to accept the humble role of an envoy, etc., to you, your forebears. Bewildered as we are by the conflicting statements of various thinkers, we know not the person who is responsible for the causes of suffering, O jewel among men. Some who deny all difference declare their own self as responsible for their suffering. Others attribute it to providence, yet others ascribe it to their own doings. A fourth school avers nature to be the cause of suffering, while still others declare God as the bestower of suffering. Some again hold that cause of suffering is something beyond the reach of speech or mind. Now investigate, O royal sage, by your own judgment, which of these views is sound. Suta continued, when Dharma spoke in this strain, Emperor Parikshit, O Shaunaka, was delusioned and with a calm mind replied to him as follows. धर्म उवाच एतद्वः पाण्डवेयानां युक्तमार्ताभयं वचः येषां गुणगुणैः कृष्णः दौत्यादौ भगवान् कृतः न वयं क्लेशबीजानि यतस्युः पुरुषर्षभ पुरुषन्तं विजानीमः वाक्यभेदविमोहिताः केचिद्विकल्पवसनाः आहुरात्मानमात्मनः दैवमन्ये परे कर्म स्वभावमपरे प्रभुम् अप्रतर्क्यादनिर्देश्यात् इति केष्वपि निश्चयः अत्रानुरूपं राजर्षेः विमृशस्व मनीषया। सूत उवाच एवं धर्मे प्रवदति स सम्राट् द्विजसत्तम समाहितेन मनसा विखेदः पर्यचष्टतम्. Okay, so we can continue reading further. Rajashri Ma, please come over. And those who want to volunteer, please raise hands. Rajovacha. 1 minute. Okay. Please. राजोवाच
धर्मं ब्रवीषि धर्मज्ञः धर्मं प्रविशि ब्रवीषि ब्रवीषि धर्मं ब्रवीषि धर्मज्ञा स धर्मोऽसि वृषरूपधृक् धर्मोऽसि वृषरूपधृक् यदधर्मकृतस्थानम् यदधर्मकृतस्थानम् सूचकस्यापि तद्भवेत् सूचकस्यापि तद्भवेत् अथवा देवमायाया अथवा देवमायाया नूनं गतिरगोचरा नूनं गतिरगोचरा चेतसो वचसश्चापि चेतसो वचसश्चापि भूतानामिति निश्चयः भूतानामिति निश्चयः तपःशौचं दया सत्यम् तपः शौचं दया सत्यम् इति पादाः कृते कृताः इति पादाः कृते कृताः अधर्मांश्चैस्त्रयो भग्नाः अधर्मांशस्त्रयो भग्नाः अधर्मांश्चैस्त्रयो अधर्मांशस्त्रयो भग्नाः स्मयसङ्गमदैस्तव मयसङ्गमदैस्तव इदानीं धर्मपादस्ते इदानीं धर्मपादस्ते सत्यं निर्वर्तयेद्यतः सत्यं निर्वर्तयेद्यतः तं विजुग् तं जिघृक्षत्यधर्मोऽयम् तञ्जिघृक्षत्यधर्मोऽयम् अनृतेनैर्धितः कलिः अनृतेनैधितः कलिः यञ्च भूर्भगवता यञ्च भूर्भगवता न्यासितोरुभरा सति सितोरुभरा सती श्रीमद्भिस्तत्पदन्यासैः श्रीमद्भिस्तत्पदन्यासैः सर्वतः कृतकौतुका सर्वतः कृतकौतुका शोचत्यश्रुकला साध्वी शोचत्यश्रुकला साध्वी दुर्भगे वोज्झिताधुना दुर्भगे वोज्झितादुना अब्रह्मण्या नृपव्याजाः अब्रह्मण्या प्र- नृपव्याजाः शूद्रा भोक्षयन्ति मा शूद्रा भोक्ष्यन्ति मामिति शूद्रा भोक्ष्यन्ति मामिति Shall I read? यस् प्लीज राजोवाच धर्मं ब्रवीषि धर्मज्ञा धर्मोऽसि वृषरूपधृक् यदधर्मकृतस्थानं सूचकस्यापि तद्भवेत् अथवा देवमायाया नूनं गतिरगोचरा चेतसो वचश्चापि भूतानामिति निश्चयः तपः शौचं दया सत्यम् इति पादाः कृते कृताः अधर्मांशैस्त्रयो भग्नाः मयं सङ्गमदैस्तव इदानीं धर्मपादस्ते सत्यं निर्वर्तयेद्यतः तञ्जिघृक्षत्यधर्मोऽयम् आणृतैनधितः कलिः इयञ्च भूर्भगवतान्यासितोरुभरा सती श्रीमद्भिस्तत्पदान्यासैः सर्वतः कृतकौतुका वन मोर
शोचत्यश्रुकला साध्वी दुर्भगेवोज्झिताधुना अब्रह्मण्यान् नृपव्याजाः शूद्रा भोक्ष्यन्ति मामिति. I'm sorry. Good. No, no problem. Good. So the king said, "You speak what is right, O knower of dharma, righteousness. Evidently, you are Dharma, the god of virtue, in the guise of a bull. You refuse to tell the name of your persecutor, only because you know that the lot which falls to a wrongdoer is also shared by the denouncer. Or the right conclusion is that the ways of the divine Maya are surely beyond the scope of the mind and speech of living beings. In the Krita A Satyayug, what had four whole feet in the form of austerity, purity, compassion, and truthfulness? Three of them have since been destroyed by the progeny of unrighteousness, that is, pride, attachment, and hauteur. Now, O Dharma, you have only one foot left in the shape of truthfulness, on which you are somehow supporting yourself. Yonder unrighteousness in the shape of Kali, however, seeks to rob you of the same, strengthened as it is by falsehood. And this cow is no other than the good Mother Earth, whose heavy burden was relieved by the Lord and who was adorned all around by his charming footprints. Forsaken by him, the Holy Mother now grieves like an unlucky woman with tears in her eyes to think that Shudras who hate the Brahmanas and pretend to be kings will rule over her. राजोवाच धर्मं ब्रवीषि धर्मज्ञः धर्मोऽसि वृषरूपधृक् यदधर्मकृतस्थानं सूचकस्यापि तद्भवेत् अथवा देवमायायाः नूनं गतिरगोचरा चेतसो वचसश्चापि भूतानामिति निश्चयः तपःशौचन्दया सत्यम् इति पादाः कृते कृताः अधर्मांशैस्त्रयो भग्नाः स्मयसङ्गमदैस्तव इदानीं धर्मपादस्ते सत्यं निर्वर्तयेद्यतः तञ्जिघृक्षत्यधर्मोऽयम् अनृतेनैधितः कलिः इयं च भूर्भगवता न्यासितोरुभरा सती श्रीमद्भिस्तत्पदं न्यासैः सर्वतः कृतकौतुका शोचत्यश्रुकला साध्वी दुर्भगे वोज्झिताधुना अब्रह्मण्या नृपव्याजाः शूद्रा भोक्ष्यन्ति मामिति. Continue. Iti dharmam mahim chaiva इति धर्मं महीं चैव सांत्वयित्वा महारथः सान्त्वयित्वा महारथः निशातमाददे खड्गम् निशातमाददे खड्गम् कलये धर्महेतवे कलये धर्महेतवे संजिघांसुमभिप्रेत्य सञ्जिघांसुमभिप्रेत्य विहाय नृपलाञ्छनम् विहाय नृपलाञ्छनम् तत्पादमूलं शिरसा तत्पादमूलं शिरसा समगाद्भयविह्वलः समगाद्भयविह्वलः पतितं पादयोर्वीरः पतितं पादयोर्वीक्ष्य. It is वीरः like that. वीरः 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 1 minute. Okay. पतितं पादयोर्वीर्यः वीरः पतितं पादयोर्वीरः करेक्ट कृपया दीनवत्सलः
कृपया दीनवत्सलः शरण्यो नावधीत् श्लोक्य शरण्यो नावधीत् श्लोक्य आह चेदौ हसन्निव। आह चेदं हसन्निव. Okay, Should I read this read? much. Yes. इति धर्मं महीं चैव सान्त्वयित्वा महारथः निशातमादते खड्गं कलये धर्महेतवे तञ्जिघांसुमभिप्रेत्य विहाय नृपलाञ्छनं तत्पादमूलं शिरसा समगाद्भयविह्वलः पतितं पादयोर्वीरः कृपया दीनवत्सलः शरण्यो नावधीत् श्लोक्य अहं चेदं हसन्निव. आह चेदौ. आह चेदं हसन्निव. Sorry. No, that's very well done. Thank you, Mark. Having thus comforted Dharma as well as Mother Earth, Parikshit, who was great warrior, drew his sharp-edged sword in order to dispose of Kali, the spring of unrighteousness. Perceiving that the king was bent upon killing him, he threw off his insignia of royalty and placed his head at the king's feet, overwhelmed with fear. The praiseworthy hero Parikshit, who was kind to me and hospitable to those who sought his protection, took compassion on Kali, who had fallen at his feet, and did not slay him, but smilingly spoke thus. इति धर्मं महीं चैव सान्त्वयित्वा महारथः निशातमाददे खड्गं कलये धर्महेतवे तञ्जिघांसुमभिप्रेत्य विहाय नृपलाञ्छनं तत्पादमूलं शिरसा समगाद्भयविह्वलः पतितं पादयोर्वीरः कृपया दीनवत्सलः शरण्यो नावधीत् श्लोक्य आह चेदौ हसन्निव. लताजी. राजोवाच राजोवाच न ते गुडाकेश यशोधराणाम् न ते गुडाकेश यशोधराणाम् बद्धाञ्जलेर्वै भयमस्ति किञ्चित् बद्धाञ्जलेर्वै भयमस्ति किञ्चित् न वर्तितव्यं भवता कथञ्चन न वर्तितव्यं भवता कथञ्चन क्षेत्रे मदीये त्वमधर्मबन्धुः क्षेत्रे मदीये त्वमधर्मबन्धुः त्वां वर्तमानन्नरदेवदेहेषु त्वां नरदेवदेहेषु अनुप्रवृत्तोऽयमधर्मपूगः अनुप्रवृत्तोऽयमधर्मपूगः लोभो नृतञ्चौर्यमनार्यमंहो लोभोऽनुत नो लोभो नृतं चौर्यमनार्यमौः ज्येष्ठा च माया कलहश्च दम्भः ज्येष्ठा च माया कलहश्च दम्भः न वर्तितव्यं तदधर्मबन्धोः न वर्तितव्यं तदधर्मबन्धोः धर्मेण सत्येन च वर्तितव्ये धर्मेण सत्येन च वर्तितव्ये. I think Navatitavyam tada dharma bandho, we said Visarga. We will not give Visarga because that would be a Sambodhan. Hmm? न वर्तितव्यं तद धर्म बंधो
ओके न वर्तितव्यं तदधर्मबन्धोः No. Ho is not visarga not to do. Dharmo. Oh, न just bandho. वर्तितव्यं तदधर्म बन्धो Okay. न वर्तितव्यं तदधर्मबन्धो धर्मेण सत्येन च वर्तितव्ये धर्मेण सत्येन च वर्तितव्ये ब्रह्मावर्ते यत्र यजन्ति यज्ञैः ब्रह्मावर्ते यत्र यजन्ति यज्ञैः यज्ञेश्वरं यज्ञवितान विज्ञाः यज्ञेश्वरै यज्ञवितान विज्ञाः यस्मिन् हरिर्भगवान् युज्यमानः यस्मिन् हरिर्भगवान् युज्यमानः इज्यामूर्तिर्यजतां शन्तनोति इज्यामूर्तिर्यजतांशं शन्तनोति कामानमोघान् स्थिरजङ्गमानाम् It is manam ending. मानम् कामानमोघान् स्थिरजङ्गमानाम् अन्तर्बहिर्वायुरिवैष आत्मा अन्तर्बहिर्वायुरिवैष आत्मा राजोवाच न ते गुडाकेशयशोधराणां बद्धाञ्जलेर्वै भयमस्ति किञ्चित् न वर्तितव्यं भवत् again over there something बद्धाञ्जलेर्वै भयमस्ति किञ्चित् न वर्तितव्यं भवता कथञ्चन क्षेत्रे मदि कथञ्चन न वर्तितव्यं भवता कथन no कथञ्चन you said halantana so it is complete कथञ्चन okay न वर्तितव्यं भवता कथञ्चन no I got the tune wrong there now वर्तितव्यं भवता कथञ्चन न वर्तितव्यं भवता कथञ्चन क्षेत्रे मदीये त्वमधर्मबन्धुः त्वां वर्तमानन्नरदेवदेहेषु अवनुप्रवृत्तोऽयमधर्मपूगः again त्वां वर्तमानन्नरदेवदेहेषु anu oh sorry I think I didn't cross out the bar okay anupravritto yamadharmapugah लोभो नृतं चौर्यमानार्यं लोभो नृतं चौर्यमनार्यमो यमौहो अनार्यम् औहो लोभो नृतं चौर्यमनार्यमौहो ज्येष्ठा च माया कलहश्च दम्भः न वर्तितव्यं तदधर्मबन्धो धर्मेण सत्येन च वर्तितव्ये ब्रह्मावर्ते यत्र यजन्ति यज्ञैः यज्ञेश्वरै यज्ञवितान विज्ञाः यस्मिन् हरिर्भगवान् युज्यमान no am I right यस्मिन् हरिर्भगवान् निज्यमानः भगवान् युज्यमानः यस्मिन् हरिर्भगवान् युज्यमानः इज्यामूर्तिर्यजतांशं तनोति कामानमोघान् स्थिरजङ्गमाना अन्तर्बहिर्वायुरिवैषि वैष आत्मा अन्तर्बहिर्वायुरिवैषात्मा
अंतर्बहिर्वायुरिवैष आत्मा. They say Bhagavatam is not easy, but actually it is only the fear. It is Anushtup Chanda. It's easy. Only thing it needs concentration, but sometimes when the mind is here and there, it's tough to get because Gita, Vishnu Sahasranam, Lalita Sahasranam, we have heard it from our Yeah. childhood. Somewhere, some word we catch somewhere. That's the only difference. This we have not heard the sloka, so we are not able to catch. So it appears difficult. But actually, it's Anushtup and this Drishtup Chandas only. Only thing, sometimes no, there are so many thoughts in the mind, it happens that the usual thing what we are doing is doesn't become that easily. Okay, so let's go ahead. The king said, "You have no cause for fear when you have joined your palms before us that have inherited the glorious traditions of Arjuna who had overcome sloth. But on no account should you stay in my realm. A friend as you are of unrighteousness. Ever since you took up your abode in the body of kings, gods among men, these numerous vices, greed, falsehood, thieving, wickedness, proneness to sin, poverty, wile, cantankerousness, and hypocrisy have followed you. Therefore, O ally of unrighteousness, you should not remain in Brahmavarta, which is fit abode for piety and truth, and where Brahmanas, well versed in elaborate ritual, propitiate the Lord of sacrifices through sacrificial performances. In this land of Brahmavarta, Lord Sri Hari abides in the form of sacrifices. Sacrifices, they have translated as yajna. Huh? So yajna and sacrifices, they are completely different to sound. So keep in mind it is yajna karmas, okay? And blesses his votaries. Nay, moving inside as well as outside all animate and inanimate beings like the air, that universal soul grants all their desires. राजोवाच न ते गुडाकेश यशोधराणां बद्धाञ्जलेर्वै भयमस्ति किञ्चित् न वर्तितव्यं भवता कथञ्चन क्षेत्रे मदीये त्वमधर्मबन्धुः त्वां वर्तमानं नरदेवदेहेषु अनुप्रवृत्तोऽयमधर्मपूगः लोभो नृतं चौर्यमनार्यमंहो ज्येष्ठा च माया कलहश्च दम्भः न वर्तितव्यं तदधर्मबन्धो धर्मेण सत्येन च वर्तितव्ये ब्रह्मावर्ते यत्र यजन्ति यज्ञैः यज्ञेश्वरं यज्ञवितान विज्ञाः यस्मिन् हरिर्भगवान् युज्यमानः इज्यामूर्तिर्यजतां शन्तनोति कामानमोघान् स्थिरजङ्गमानाम् अन्तर्बहिर्वायुरिवैष आत्मा. We do next 3 for you, Lataji. Suta uvacha सूत उवाच परीक्षितैव परीक्षितैव मादिष्टः परीक्षितैव मादिष्टः सकलिर्जातवेपथुः सकलिर्जातवेपथुः समुद्यतास्सि माहेदम् समुद्यतासि माहेदम् दण्डपाणिमिवोद्यतम् दण्डपाणिमिवोद्यतम् कलिरुवाच कलिरुवाच यत्र क्वचन वत्स्यामि यत्र क्वचन वत्स्यामि सार्वभौमतवाज्ञया सार्वभौमत्तवाज्ञया रक्षये तत्र तत्रापि लक्षये तत्र तत्रापि वामात्तेषु शरासनम् त्वामात्तेषु शरासनम्
तन्मे धर्मभृतां श्रेष्ठ तन्मे धर्मभृतां श्रेष्ठ स्थानं निर्देष्टुमर्हसि। स्थानं निर्देष्टुमर्हसि। यत्रैव नियतो वत्स्यः यत्रैव नियतो वत्स्यः यत्रैव नियतो वत्स्यः आतिष्ठंस्तेऽनुशासनम्। आतिष्ठंस्तेऽनुशासनम्। सूत उवाच परीक्षितैव मादिष्टः सकलिर्जातवेपतुः तमुद्यतासि माहेदम् दण्डपाणिमिवोद्यतम्। कलिरुवाच यत्र क्वचन वत्स्यामि सार्वभौमत्तवाज्ञया लक्ष्ये तत्र तत्रापि त्वामात्तेषु शरासनम्। तन्मे धर्मभृतां श्रेष्ठ स्थानं निर्देष्टुमर्हसि। यत्रैव नियतो वत्स्यः आतिष्ठंस्तेऽनुशासनम्। Suta continued. Kali trembled to hear this command of King Parikshit. He made the following request to the king, who stood ready to strike with his uplifted sword, as Yama with his rod of punishment. Kali said, "Wherever I think of taking up my abode in obedience to your command, O Emperor, I find you bow and arrow in hand. Therefore, O jewel among champions of righteousness, it behoves you to tell me the place where I may settle down permanently in compliance with your orders." Vatsyaha only should be right. Vatsya. Okay, I have a doubt now. Okay, let it be. Suta uvacha parikshitaiva madishtah सकलिर्जातवेपथुः तमुद्यतासि माहेदम् दण्डपाणिमिवोद्यतम्। कलिरुवाच यत्र क्वचन वत्स्यामि सार्वभौमतवाज्ञया लक्ष्ये तत्र तत्रापि त्वामात्तेषु शरासनम्। तन्मे धर्मभृतां श्रेष्ठ स्थानं निर्देष्टुमर्हसि। यत्रैव नियतो वत्स्यः आतिष्ठंस्तेऽनुशासनम्। सूत उवाच सूत उवाच अभ्यर्थितस्तदा तस्मै अभ्यर्थितस्तदा तस्मै स्थानानि कलये ददौ। स्थानानि कलये ददौ। द्यूतं पानं स्त्रियः सूना द्यूतं पाणौ स्त्रियः सूना यत्राधर्मश्चतुर्विधः यत्राधर्मश्चतुर्विधः पुनश्च याचमानाय पुनश्च याचमानाय जातरूपमदात् प्रभुः। जातरूपमदात् प्रभुः। ततो नृतं मदं कामम् ततो नृतं मदं कामम् रजो वैरं च पञ्चमम् रजो वैरं च पञ्चमम् अमूनि पञ्चस्थानानि अमूनि पञ्चस्थानानि यधर्मप्रभवः कलिः यधर्मप्रभवः कलिः औत्तरेयेण दत्तानि औत्तरेयेण दत्तानि न्यवसत्तन्निदेशकृत् न्यवसत्तन्निदेशकृत् अथैतानि च सेवेत। अथैतानि न सेवेत। Did I say ch over there? अथैतानि न सेवेत अथैतानि न सेवेत। बुभूषुः पुरुषः क्वचित् बुभूषुः पुरुषः क्वचित् विशेषतो धर्मशीलः
विशेषतो धर्मशीलः राजा लोकपतिर्गुरुः राजा लोकपतिर्गुरुः वृषस्य नष्टां स्त्रीन् पादान् वृषस्य नष्टां स्त्रीन् पादान् तपः शौचं दयामिति तपः शौचन्दयामिति प्रतिसन्दध आश्वास्य प्रतिसन्दध आश्वास्य महीं च समवर्धयत् महीं च समवर्धयत् स एष एतर्ह्यधा स एष एतर्ह्यध्यास्तः त एष ये तर्ह्यध्यास्तः तः विसर्ग इस् देर् स एष ये तर्ह्यध्यास्तः आसनं पार्थिवोचितम् आसनं पार्थिवोचितम् पितामहेनोपन्यस्तम् पितामहेनोपयन् नो नोपन्यस्तम् पितामहेनोपन्यस्तम् उपन्यस्तम् इस् द पितामहेन उपन्यस्तम् पितामहेनोपन्यस्तम् पितामहेनोपन्यस्तम् राज्ञारण्यं विविक्षता राज्ञारण्यो विविक्षता आस्तेऽधुना स राजर्षिः आस्तेऽधुना स राजर्षिः कौरवेन्द्रश्रियोल्लसन् कौरवेन्द्रश्रियोल्लसन् गजाह्वये महाभागः गजाह्वये महाभागः चक्रवर्ती बृहच्छ्रवाः चक्रवर्ती बृहच्छ्रवाः इत्थं भूतानुभावोऽयम् इत्थं भूतानुभावोऽयम् अभिमन्युसुतो नृपः अभिमन्युसुतो नृपः यस्य पालयतः क्षोणीम् यस्य पालयतः क्षोणीम् यूयं सत्राय दीक्षिताः यूयं सत्राय दीक्षिताः ॐ तत्सत् इति श्रीमद्भागवते महापुराणे ॐ तत्सत् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां पारमहंस्यां संहितायां प्रथमस्कन्धे कलिनिग्रहो नाम सप्तदशोऽध्यायः हरि ओम् तत्सत् प्रथमस्कन्धे कलिनिग्रहो नाम सप्तदशोऽध्यायः ॐ तत्सत् सूत उवाच अभ्यर्थितस्तदा तस्मै स्थानानि कलये ददौ द्यूतं पाणौ स्त्रियः सूना यत्राधर्मश्चतुर्विधः पुनश्च याचमानाय जातरूपमदात् प्रभुः ततो नृतं मदं कामं रजो वैरं च पञ्चमम् अमूनि पञ्चस्थानानि ह्यधर्मप्रभवः कलिः औत्तरे औत्तरेयेण दत्तानि न्यवसत्तन्निदेशकृत् अथैतानि न सेवेत बुभूषुः पुरुषः क्वचित् विशेषतो धर्मशीलः राजा लोकपतिर्गुरुः वृषस्य नष्टौ स्त्रीन् पादान् तपः शौचं दयामिति प्रतिसन्धत आश्वास्य महीं च समवर्धयत् स एष ये तर्ह्यधास्यतः ध्यास्तः एतद्ध्यास्तः स एष यतर्ह्यध्यास्तः
आसनं पार्थिवोचितं पितामहेनोपयन् नोपन्स्यम् Yes. नोपन्यस्तं No, no fun. No, you keep with the pa. So then yastam you will cut. Pitamahe no panyastam. पितामहेनोपन्यस्तं राज्ञारण्यो विविक्षता आस्ते नुधा स राजर्षिः Nudhana, dhuna. Adhuna. Aste adhuna. आस्ते धुना स राजर्षिः कौरवेन्द्रश्रियोल्लसन् गजाह्वये महाभागः चक्रवर्ती बृहच्छ्रवः इत्यं Vaha. Virga. Duhachara. चक्रवर्ती बृहच्छ्रवाः इत्थं भूतानुभावोऽयम् अभिमन्युसुतो नृपः यस्य पालयतः क्षोणीं यूयं सत्राय दीक्षिताः ॐ तत्सत् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे कलिनिग्रहो नाम सप्तदशोऽध्यायः हरिः ओम् Okay, so Suta continued. Thus entreated by Kali, the king then allocated to him the following four places: dice, wine, women, and shambles, the hotbeds of four vices: falsehood, intoxication, passion, and cruelty, which denotes. So that Dyutam Panam Striyasuna, verse 38. On Kali asking for more abodes, the mighty king assigned him gold as the fifth abode. None of our Indian weddings are competing with gold, huh? Thus, he allotted to him falsehood, intoxication, passion, and slaughter with animosity as the fifth. In obedience to the king's command, Kali, the progenitor of unrighteousness, occupied these five abodes assigned by Parikshit. What is gold translate? Because gold we are saying Lakshmi. Okay, let us go back. In obedience to the king's command, Kali, the progenitor of unrighteousness, occupied these five abodes assigned by Parikshit, the son of Uttara. Hence, a man seeking blessedness, especially a pious of monarch, a leader of the people, and religious preceptor, should never resort to these. The king then restored the three lost legs of the bull, that is, penance, purity, and compassion, and comforted and cherished Mother Earth. The self same monarch still occupies the royal throne, which was bequeathed to him by his granduncle, King Yudhishthira, while retiring to the forest. Shining with the glory of the Kaurava kings, that most blessed emperor of extensive renown, the royal sage Parikshit, dwells even now at Hastinapur. Such is the majesty of King Parikshit, the son of Abhimanyu, during whose rulership over the earth you have undertaken the vow of performing this yajna. Thus ends the 17th discourse entitled The Subjugation of Kali in book of the great and glorious Bhagavad Purana, otherwise known as the Paramahamsa Samhita. सूतवाच अभ्यर्थितस्तदा तस्मै स्थानानि कलये ददौ द्यूतं पानौ स्त्रियः सूना यत्राधर्मश्चतुर्विधः पुनश्च याचमानाय जातरूपमदात् प्रभुः ततोऽमृतं मदं कामं व्रजो वैरं च पञ्चमम् अमूनि पञ्चस्थानानि यधर्मप्रभवः कलिः औत्तरेयेण दत्तानि न्यवसत्तन्निदेशकृत् अथैतानि च सेवेत बुभूषुः पुरुषः क्वचित् विशेषतो धर्मशीलः राजालोकपतिर्गुरुः वृषस्य नष्टां स्त्रीन् पादान् तपः शौचं दयामिति प्रतिसन्दध आश्वास्य महीं च समवर्धयत्
स एष एतह्यध्यास्तः आसनं पार्थिवोचितं पितामहेनोपन्यस्तं राज्ञारण्यं विविक्षत आस्ते धुना स राजर्षिः कौरवेन्द्र श्रियोल्लसन् गजाह्वये महाभागः चक्रवर्ती बृहच्छ्रवाः इत्थं भूतानुभावोऽयम् अभिमन्युसुतो नृपः यस्य पालयतः क्षोणी यूयं सत्राय दीक्षिताः ॐ तत्सत् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे कलिनिग्रहो नाम सप्तदशोऽध्यायः। हरि ओम् तत्सत्। सदा सर्वत्र गोविन्दनाम संकीर्तनं गोविन्दा गोविन्दा नारायण अखिल गुरो भगवन् नमस्ते। With His grace, we have finished this chapter. We have 2 more chapters to go to complete actually our first skandha. In the next chapters, there are about 50 mantras, which we are not going to finish in one session. Our time is up, but we can squeeze 10 verses in this session before the daily Gita begins so that we can complete our time. Yeah. ॐ अथाष्टादशोऽध्यायः ॐ अष्टादशोऽध्यायः सूत उवाच सूत उवाच यो वै द्रोण्यस्त्रविप्लुष्टः यो वै द्रोण्यस्त्रविप्लुष्टः न मातुरुदरे मृतः न मातुरुदरे मृतः अनुग्रहाद् भगवतः अनुग्रहाद् भगवतः कृष्णस्याद्भुतकर्मणः कृष्णस्याद्भुतकर्मणः ब्रह्मकोपोत्थिताद्यस्तु ब्रह्मकोपोत्थिताद्यस्तु ब्रह्म ब्रह्मकोपोत्थिताद्यस्तु रक्षकात् प्राणविप्लवात् तक्षकात् प्राणविप्लवात् न सम्मुमोहोरुभयात् न सम्मुहोरुभयात् सम्मुमोहो न सम्मुमोहुरुभयात् भगवत्यर्षिताशयः भगवत्यर्पिताशयः. भगवत्यर्षिताशयः. It is written as Arpita. Okay, then it could be Arpita only. Anybody else's book has Arpita? Bhagavatam Moolam Veena, you can refer. Bhagavatya Shaya. Yeah, it is Bhagavati Arpita. Arpita. So then, whoever is having Shri like this, we'll make it over there. Okay. Bhagavattarpitashayah. भगवत्यर्पिताशयः Utsrujya sarvatah sangam. उत्सृज्य सर्वतः सङ्गम् Vijñātājita samsthitiः. विज्ञाताजितसंस्थितिः Vayyasakerjahau शिष्यः. वैयासकेर्जहौ शिष्यः गङ्गायां स्वङ्कलेवरम्. गङ्गायां स्वं कलेबरम् नोत्तमश्लोकवार्तानाम्. नोत्तमश्लोकवार्तानां जुषतां तत्कथामृतम्. जुषतां तत्कथामृतम् स्यात् सम्भ्रमोऽन्तकालेऽपि. स्यात् सम्भ्रमोऽन्तकालेऽपि स्मरतां तत्पदाम्बुजम्. परतां तत्पदाम्बुजम्
तावत् कलिर्न प्रभवेत् तावत् कलिर्न प्रभवेत् विद्वा प्रविष्टोऽपीह सर्वतः प्रविष्टोऽपीह सर्वतः यावदीशो महानुर्व्याम् यावदीशो महानुर्व्याम् आभिमन्यव एकराट् आभिमन्यव एकराट् यस्मिन्न हनियर्ह्येव यस्मिन्न हनियत्येव भगवानुत्ससर्जगाम् भगवानुत्ससर्जगाम् तदैवेहानुवृत्तोऽसौ तदैवेहानुवृत्तोऽसौ अधर्मप्रभवः कलिः अधर्मप्रभवः कलिः नानुद्वेष्टि कलिं सम्राट् नानुद्वेष्टि कलिं सम्राट् सारङ्ग इव सारभुक् सारङ्ग इव सारभुक् कुशलान्याशु सिद्ध्यन्ति कुशलान्याशु सिद्ध्यन्ति नेतराणि कृतानि यत् नेतराणि कृतानि यत् किन्नु बालेषु शूरेण किन्नु बालेषु शूरेण कलिना धीरभीरुणा कलिना धीरभीरुणा अप्रमत्तः प्रमत्तेषु अप्रमत्तः प्रमत्तेषु यो वृको नृषु वर्तते यो वृको नृषु वर्तते वृको what you have यो वृको वृ वृ oh, यो correct. वृको नृषु वर्तते उपवर्णितमेतद्वः उपवर्णितमेतद्वदः वदः no only वः उपवर्जितमेतद्वः उपवर्जित you have उपवर्णित उपवर्णित वर्णिता only is there okay उपवर्णितमेतद्वः पुण्यं पारीक्षितं मया पुण्यं पारीक्षितं मया वासुदेव कथोपेतम् वासुदेव कथोपेतम् आख्यानं यदपृच्छत आख्यानं यदपृच्छत या याः कथा भगवतः यायाः कथा भगवतः कथनीयोरुकर्मणः कथनीयोरुकर्मणः गुणकर्माश्रयाः पुंभिः गुणकर्माश्रयाः पुंभिः संसेव्यास्ता बुभूषुभिः संसेव्यास्ता बुभूषुभिः सूत उवाच यो वै द्रौण्यस्तविप्लुष्टः न मातुरुदरे मृतः अनुग्रहात् भगवतः कृष्णस्याद्भुतकर्मणः ब्रह्मकोपोत्थिताद्यस्तु तक्षकात् प्राणविप्लवात् न सम्मुमोहोरुभयात् भगवत्यर्पिताशयः उत्सृज्य सर्वतः सङ्गं विज्ञाताजितसंस्थितिः वैयासकेर्जहौ शिष्यः गङ्गायां स्वं कलेबरम् उत्तमश्लोकवार्तानां जुषतां तत्कथामृतं स्यात् सम्भ्रमोऽन्तकालेऽपि स्मरतां तत्पदाम्बुजं तावत् कलिर्न प्रभवेत् प्रविष्टोऽपीह सर्वतः
यावदीशो महानुर्व्याम् आभिमन्यवयेकराट् यस्मिन्नह नियत्यर्ह्येव भगवानुत्ससर्जगाम् तदैवेहानुवृत्तोऽसौ अधर्मप्रभवः कलिः नानुद्वेष्टि कलिं सम्राट् सारंग इव सारभुक् कुशलान्यासु सिद्ध्यन्ति नेतराणि कृतानि यत् किन्नु बालेषु शूरेण कलिना धीरभीरुणा अप्रमत्तः प्रमत्तेषु यो वृकोनृषु वर्तते उपवर्णितमेतद्वः पुण्यं पारीक्षितं मया वासुदेव कथोपेतम् आख्यानं यदपृच्छत यायः कदा भगवतः कथनीयोरुकर्मणः गुणकर्माश्रयः पुंभिः संसेव्यास्ता बुभूषुभिः. Thank you, Ma. Thank you. Lovely. So Suta continued, though scorched in the mother's womb by the missile discharged by Ashwatthama, the son of Drona, King Parikshit did not die, was saved from extinction by the grace of Lord Krishna of marvelous deeds. Having given his mind and heart to the Lord, he did not feel embarrassed even when faced with terrible fear of meeting his death at the hands of the serpent Takshaka, spurred on by the anger curse of a Brahmana boy. Shaking off attachment to everything, he accepted the discipleship of the sage Shuka, the celebrated son of Vyasa, and having realized the truth about Lord Sri Hari, cast off his body on the bank of Ganga. No confusion arises even at the hour of death in the mind of those who talk of none else than Lord Sri Krishna of excellent renown, enjoy his nectar-like stories, and contemplate on his lotus feet. Kali was powerless on this earth, even though he had penetrated every part of it, so long as the great King Parikshit, son of Abhimanyu, continued to rule over the same as its undisputed sovereign. As a matter of fact, Kali, the progenitor of unrighteousness, had set his foot on the earth the very day, nay, the very moment the Lord quitted it. The emperor, however, who like the bee drew the best out of everything, bore no grudge to Kali, for he knew that in this age meritorious acts bear fruit immediately as soon as they are projected, but not so the other sinful acts which yield fruit only when they are actually committed. In fact, of what account is Kali, who is heroic in the midst of children, the ignorant, but is cowardly before the wise, strong-minded, and who, like the wolf, is ever alert to take the unwary men by surprise? I have thus related to you, O sages, the sacred life account of King Parikshit, connected as it is with the story of Lord Sri Krishna, son of Vasudeva. This was what you inquired of me. Lord Sri Krishna performed many a deed which is a fit subject for discourse. Men seeking blessedness should therefore listen with rapt attention to all his stories that depict his virtues and narrate his exploits. We have a minute. Maybe in a minute I can read 10 verses, I doubt. I think we can do the reading in the next session. We'll start soon after the close with this because it is very late in Singapore. So anyways, we've got the gist of what it is and we'll take it in the next session. Any doubts in pronunciation towards Sapni? Om Purnamadav Purnamidam Purnat Purnamudachyate Purnasya Purnamadaya
पूर्णमेवावशिष्यते। ॐ शान्ति शान्ति शान्तिः। हरिः ओम् श्रीगुरुभ्यो नमः। हरिः ओम् श्रीकृष्णार्पणमस्तु। Hari Om everyone. Thank you for Thank you, joining. Varshaji. Next Thank week you. we meet. Thank you, Hopefully we can Varshaji. do 40 verses to complete this chapter. Then we have only one to go to complete our first kanna. Great. So Thank I you, think Varshaji. 19 chapters are there. We can at least 6 of us can volunteer and take up three chapters to summarize. Just a thought so that the first canto is there in our mind. No need to chant any verse, nothing chanting. Some English summary. If we can volunteer and pick it up, that would be very nice. I'll put Okay. it in the group. Okay. Then by on that pretext, we have only little portion to read to bring out the best of it as what has happened in 10 minutes. Okay. Okay. Thank you. See you all next Thank you. week. Hari Om, everyone. Thank And you. do see my WhatsApp status on the Okay. update of article about that. Okay. I saw it on Facebook. Thank you. Beautiful. Lucky you. Sing. Thank you. Surprises, miracles, and unprecedented things happen. Twice I could go inside the temple where people are waiting for hours in the queue. Previous night onwards for the next day, 10 hours, 12. You have all blessings of goddess. That's And all. well wishes of all your Ashirvads are there, ma. That's how it is happening so easily. I just can't tell so easily. And stone throw away from the temple means 2 minutes in walking to the temple where I could do the Pongala. It was how it happened, how the convenience. God. People waited 12 hours. I also went 12 hours before previous night, only 1:30 only I went. But I was not waiting or standing somewhere in order to, because it would close, the roads would close. Then you have to walk many kilometers. But otherwise, up to a certain limit with the vehicle, we can go till that time. So went early. And something happened. Thank you, all of you, for putting me into your well-wishing list. Each time I read it, each time I encash it, such divine satsangs and things. Thank you. Thank you, Varshaji. Thank you. Thank you. Thank you. Thank you. Hari Om.